अथैकादशः सर्गः। स बभूव कृशो राजा मैथिलीकाममोहितः असन्मानाच्च सुहृदाम् पापः पापेन कर्मणा अतीव कामसम्पन्नो वैदेहीमनुचिन्तयन् अतीतसमये काले तस्मिन् वै युधि रावणः अमात्यैश्च सुहृद्भिश्च प्राप्तकालममन्यत स हेमजालविततम् मणिविद्रुमभूषितम् उपगम्य विनीताश्वमारुरोहमहारथम् तमास्थाय रथश्रेष्ठम् महामेघसमस्वनम् प्रययौ रक्षसाम् श्रेष्ठो दशग्रीवः सभाम् प्रति असि चर्मधरा योधाः सर्वायुधधरास्ततः राक्षसा राक्षसेन्द्रस्य पुरस्तात् सम्प्रतस्थिरे नानाविकृतवेषाश्च नानाभूषणभूषिताः पार्श्वतः पृष्ठतश्चैनम् परिवार्य ययुस्तदा रथैश्चातिरथाः शीघ्रम् मत्तैश्च वरवारणैः अनूत्पेतुर्दशग्रीवमाक्रीडद्भिश्च वाजिभिः गदापरिघहस्ताश्च शक्तितोमरपाणयः परश्वधधराश्चान्ये तथान्ये शूलपाणयः ततस्तूर्यसहस्राणाम् सञ्जज्ञे निस्वनो महान् तुमुलः शङ्खशब्दश्च सभाम् गच्छति रावणे स नेमिघोषेण महान् सहसाभिनिनादयन् राजमार्गम् श्रियाजुष्टम् प्रतिपेदे महारथः विमलम् चातपत्रम् च प्रगृहीतमशोभत पाण्डुरम् राक्षसेन्द्रस्य पूर्णस्ताराधिपो यथा हेममञ्जरिगर्भे च शुद्धस्फटिकविग्रहे चामरव्यजने तस्य रेजतुः सव्यदक्षिणे ते कृताञ्जलयः सर्वे रथस्थम् पृथिवी स्थिताः राक्षसा राक्षसश्रेष्ठम् शिरोभिस्तम् ववन्दिरे राक्षसैस्तूयमानः सञ्जयाशीर्भिररिन्दमः आससादमहातेजाः सभाम् विरचिताम् तदा सुवर्णरजतास्तीर्णाम् विशुद्धस्फटिकान्तराम् विराजमानो वपुषा रुक्मपट्टोत्तरच्छदाम् ताम् पिशाचशतैः षड्भिरभिगुप्ताम् सदा प्रभाम् प्रविवेश महातेजाः सुकृताम् विश्वकर्मणा तस्याम् तु वैदूर्यमयम् प्रियकाजिनसंवृतम् महत्सोपाश्रयम् भेजे रावणः परमासनम् ततः शशासेश्वरवद्दूतान् लघुपराक्रमान् समानयत मे क्षिप्रमिहैतान् राक्षसानिति कृत्यमस्ति महज्जाने कर्तव्यमिति शत्रुभिः राक्षसास्तद्वचः श्रुत्वा लङ्कायाम् परिचक्रमुः अनुगेहमवस्थाय विहारशयनेषु च उद्यानेषु च रक्षांसि चोदयन्तो ह्यभीतवत् ते रथाम् प्रचरा एके द्रप्तानेके दृढान्हयान् नागानेकेऽधिरुरुहुर्जग्मुश्चैके पदातयः सा पुरी परमाकीर्णा रथकुञ्जरवाजिभिः सम्पतद्भिर्विरुरुचे गरुत्मद्भिरिवाम्बरम् ते वाहनान्यवस्थाय यानानि विविधानि च सभाम् पद्भिः प्रविविशः सिंहागिरिगुहामिव राज्ञः पादौ गृहीत्वा तु राज्ञा ते प्रतिपूजिताः पीठेष्वन्ये वृषीष्वन्ये भूमौ केचिदुपाविशन् ते समेत्य सभायाम् वै राक्षसा राजशासनात् यथार्हमुपतस्थुस्ते रावणम् राक्षसाधिपम् मन्त्रिणश्च यथा मुख्या निश्चितार्थेषु पण्डिताः अमात्याश्च गुणोपेताः सर्वज्ञा बुद्धिदर्शनाः समीयुस्तत्र शतशः शूराश्च बहवस्तथा सभायाम् हेमवर्णायाम् सर्वार्थस्य सुखाय वै ततो महात्मा विपुलम् सुयुग्यम् रथम् वरम् हेम विचित्रिताङ्गम् शुभम् समास्थाय ययौ यशस्वी विभीषणः संसदमग्रजस्य स पूर्वजाया वरजः शशंस नामाथ पश्चाच्चरणौ अवन्दे
शुकः प्रहस्तश्च तथैव तेभ्यो ददौ यथार्हम् पृथगासनानि सुवर्णनानामणिभूषणानाम् सुवाससाम् संसदि राक्षसानाम् तेषाम् परार्घ्या गुरुचन्दनानाम् स्रजाम् च गन्धाः प्रबभुः समन्तात् न चुक्रुशुर्नानृतमाह कश्चित् सभासदो नापि जजल्पुरुच्चैः संसिद्धार्थाः सर्व एवोग्रवीर्या भर्तुः सर्वे ददृशुश्चाननन्ते स रावणः शस्त्रभृताम् मनस्विनाम् महाबलानाम् समितौ मनस्वी तस्याम् सभायाम् प्रभया चकाशे मध्ये वसूनामिव वज्रहस्तः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 11 सर्गः।